व्याख्यामुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयात्तरङ्गमहिमां मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासुः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति यत् महाभाष्यस्य तृतीयाध्यायस्य प्रथमपादस्य व्याख्यानं प्रचलति। तत्रादौ अद्य तत्रोपदं सप्तमीस्थम् इति सूत्रस्य व्याख्यानं भवति। पूर्वदिने अत्र विचारः सञ्जातः स्थो इति ग्रहणस्य का आवश्यकता, तत्र भगवता भाष्यकारेण अत्र समाधानं विहितमासीत् यत् यदा अत्र केवलं तत्रोपदं सप्तमी इत्युच्यते तदा यत्र सप्तम्याः श्रवणं तत्रैव उपपदसंज्ञा स्यान्यत्र न स्यात् तथा स्तम्भनिर्मः करणे जपः, किन्तु कुम्भकारः नगरकारः इत्यादि विश्लेषु न भवेत् इति कृत्वा सर्वत्र तथार्थम् अत्र स्थ इति ग्रहणं करणीयम् इति समाहितमासीत्। अद्य अग्रे विचारः भवति यत् तत्रोपदं सप्तमीस्थं तत्र ग्रहणस्य किं प्रयोजनं वर्तते, अथ तत्र ग्रहणं किमर्थम्। वार्तिकरः समाधानत्वेन वदति तत्र ग्रहणं विषयार्थम्। अत्र तत्र ग्रहणं क्रियते किमर्थं, विषयार्थम्। विषयः प्रतिनिर्दिश्यते, विषयस्य अत्र प्रतिनिर्देशः भवति। कथं प्रतिनिर्देशः भवति, तत्र एतस्मिन् धात्वाधिकारे सप्तमी निर्दिष्टम् उपपदसंज्ञं भवति इति उपपदसंज्ञा सिद्धा भवति। किं तात्पर्यम् एतस्य, धातोः अधिकारः अस्ति, धातोः इति विषये वयं तत्र विचारं कृतवन्तः। धात्वाधिकारे यत्र कुत्रापि सप्तमी निर्दिष्टं वर्तते यथा कर्मण्यण् इत्यादिषु स्थलेषु, तत्र यत् सप्तमी निर्दिष्टं यत् पदं वर्तते तत् उपपदसंज्ञं भवति। तत्र इति विषयग्रहणं यथा पूर्वमुक्तं विषयार्थम् अत्र वर्तते। सप्तमी विषये यत्र सप्तम्याः निर्देशः वर्तते तत्र सर्वत्र तस्य उपपदसंज्ञा भवति। अत्र तत्र ग्रहणेन अधिकार परामर्शे स्पष्टा प्रतिपत्तिर्भवति। अत्र कैयटः एतस्मिन् विषये प्रतिपादयति उपपदसंज्ञा उत्तरत्र अधिकारात् अत्रैव धात्वाधिकारे परे भविष्यति इति प्रश्नः। उपपदसंज्ञा उत्तरत्र अधिकारात्, उत्तरत्र अतः सर्वत्र उपपदसंज्ञायाः उत्तरत्र अधिकारः वर्तते। अत्रैव धात्वाधिकारी भविष्यति। किम् अत्रैव धात्वाधिकारी भविष्यति अन्यत्र वा इति प्रश्नः। अग्रे तत्र प्रतिपादयन् कथयति यत् प्रतिसूत्रम् अधिकारः आश्रियमाणे गौरवं स्यात्। प्रतिसूत्रं तस्य अधिकारः स्यात्। प्रतिसूत्रम् अधिकारे आश्रियमाणे, अर्थात् प्रत्येकं सूत्रम् अधिकारसूत्रम् अस्ति इति यदा स्वीक्रियते तदा गौरवं स्यात्। तत्र ग्रहणे तु क्रियमाणे अनेनैव वाक्येन परिपूर्णत्वात् संज्ञा विधीयते। अर्थात् यत्र कुत्रापि सप्तम्याः विषयः वर्तते तत्र सर्वत्र तस्य उपपदसंज्ञा भवति इति अनेन रीत्या अत्र तथा समाधानम् अत्र भवति। अग्रे तत्र वार्तिककारः वार्तिकं प्रस्तौति उपपदसंज्ञायां समर्थवचनम्। उपपदसंज्ञायां समर्थग्रहणं करणीयम्। उपपदसंज्ञायां समर्थग्रहणं कर्तव्यं। किमर्थं कर्तव्यं समर्थग्रहणम् इति विषये तत्र काचित् जिज्ञासा भवति।
भाष्यकारः अत्र एतत् वार्तिकं याचक्षाणः कथयति यत् समर्थम उपपदम प्रत्ययस्य इति वक्तव्यम्। समर्थम उपपदम प्रत्ययस्य इति वक्तव्यम्। प्रत्ययस्य समर्थम उपपदम भवति इति करणीयम्। तेन किं स्यात्? आहर कुंभम करोति कटम। अत्र कुंभम यत् वर्तते, कटम यत् वर्तते, तत् प्रत्यय विषय तत्र उपपदम तथा भूतम नास्ति इति कृत्वा अत्र न भवति। वार्तिककारः यत् उक्तवान्, यच्च भाष्यकृता व्याख्यातवान्, भाष्यकारः व्याख्यातवान्, तस्मिन् विषये कैयटः तत्र सम्यक्तया तस्य व्याख्यानं विदधाति। सः कथयति इह यदा त्रिकः प्रातिपदिकार्थः, त्रिकः नाम स्वार्थ द्रव्य लिंगम, स्वार्थः द्रव्यम लिंगम इति त्रयः यदा प्रातिपदिकार्थत्वेन गृह्यन्ते तदा विभक्ति मंत्रेण कर्माधिकरणाद्युपपदं न भविष्यति। तदा विभक्ति मंत्रेण यावत् विभक्ति मंत्रेण यावत् विभक्तिर्न भवति तावत् कर्माधिकरणात् उपपदं न भविष्यति। अवश्योत्पत्तव्यं विभक्तः, अतः विभक्ति योजना तत्र करणीया एव। ततश्च पदविधित्वात्, यतोहि तदा तत्र विभक्तिर्भवति तदा पदसंज्ञा भवति, पदसंज्ञा पदविधित्वं भवति, पदविधित्वात् समर्थ परिभाषा उपस्थानं भवत्येव। समर्थ परिभाषा इत्यनेन समर्था पदविधि, पदसंबंधी यो विधि समर्थाश्रितो भवति। अत्र समर्थो नाम एकार्थी भाव रूपः सामर्थ्य, तत्र समर्था भवति। पृथगर्थानां पदानां एक धर्मावच्छिन्नानां एक धर्मवच्छिन्न संसर्गेण एक धर्मवच्छिन्ने अन्वयः साहित्यम् इति साहित्य पदार्थः समर्थ पदार्थः। ततश्च पदविदित्वा समर्थ परिभाषा उपस्थानं भवत्येव। चतुष्क पक्षे पंचम पक्षे वा प्रातिपदिकस्यैव कर्मादिवाचित्वात् पदवित्वाभावात् समर्थ परिभाषान् उपस्थानात् समर्थ वचनं कर्तव्यमिति भावः। किंतु यदा चतुष्कम प्रातिपदिकार्थः स्वार्थ द्रव्य लिंग संख्या इति पक्षः, अथवा पंचकम प्रातिपदिकार्थः स्वार्थ द्रव्य लिंग संख्या कारकम, यदा एवं रूपेण प्रातिपदिकस्य स्थितिः भवति प्रातिपदिकार्थत्वेन तदा प्रातिपदिकस्यैव कर्मवाचित्वात् तत् प्रातिपदिकमेव कर्मवाचकं भवति, संख्यावाचकं भवति। तदा पदविधित्वं तत्र नास्ति। पदविदित्वाभावात् समर्थ परिभाषा यः तत्र उपस्थानं न स्यात्। अतः तस्याम् अवस्थायाम्, अर्थात् पंचकं प्रातिपदिकार्थ इति पक्षे चतुष्कं प्रातिपदिकार्थ इति पक्षे समर्थ परिभाषायाः अनुपस्थानात् तत्र समर्थ वचनं कर्तव्यम् इति भाष्यपङ्क्तेः आशयः इति कैयटः अत्र कथयति। यथा आहर कुंभम इत्यत्र कुंभ शब्दः उपपदे करोतेः अण् प्रत्ययः। कुंभ शब्दे उपपदे अत्र क्री धातुः अत्र अण् प्रत्ययः भवति। उपद समासस्तु सामर्थ्याभावत् न भवति। अत्र उपद समासः नास्ति, तो सामर्थ्यं तथा नास्ति, अतः अत्र न भवति। एवम् अत्र विचारः कैयटस्य सञ्जातः। भाष्यकारः एतस्मिन् विषये किञ्चित् अन्यं विचारं प्रस्तौति। सः आक्षिपति अथ क्रियमाणे चापि समर्थग्रहणे, यत्र भवतरां समर्थग्रहणं क्रियते, किन्तु महान्तं कुंभं करोति इति विग्रहे किं कर्मण्यण् इति सूत्रेण अण् प्रत्ययः भवति वा न वा भवति इति प्रश्नः। यतोहि महान्तं कुंभं करोति इति विषये महान्तं कुंभम् इति तत्र उपपदं भवति, क्री धातुः भवति, अतः अत्र अण् प्रत्ययः कथनीयः इति कस्यचित् प्रश्नः। भाष्यकारः समाधाय न वा भवितव्यं महाकुंभकार इति। तत्र महाकुंभकार इति न भवितुमर्हति अनेन विग्रहेण। कथं न भवितव्यं? भवितव्यं यदा एतद् वाक्यं भवति, यदा एतद् वाक्यं तथा स्यात्। वाक्यस्वरूपं कथं भवति?
तदा उच्यते महान् कुम्भः इति महाकुम्भः। अत्र पूर्वं कर्मधारय समासः भवति। अनन्तरं महाकुम्भं करोति इति यदा वाक्यम् एवं भूतं जायते तदा अत्र महाकुम्भम् इत्यस्य उपपदसंज्ञा भवति। तदा उपपदे सति अत्र क्री धातोः अत्र अणि प्रतिकृत्ये सति महाकुम्भकार इति प्रयोगः भवितुम् अर्हति। यदा तु एतद् वाक्यं भवति महान्तं कुम्भं करोति तदा न भवितव्यम्। महान्तं कुम्भं करोति यदा एवं भूतं यदा वाक्यं वर्तते तदा न भवति। यदा च प्राप्नोति तदा मा भूत्। अत्र यदा च प्राप्नोति तदा मा भूत् अर्थात महान्तं कुम्भम् एतस्याम् अवस्थायां चेत् अत्र प्राप्नो उपपद संज्ञा सा उपपद संज्ञा अत्र न भवेत्। एतदर्थम् अत्र समर्थ ग्रहणं करणीयम् इति कथनस्य आशयः। यतो हि महाकुम्भं करोति इत्यत्र महत्वयुक्तस्य कुम्भस्य करोतिना सामर्थ्यं तत्र वर्तते, किन्तु महान्तं कुम्भं करोति इत्यत्र सामर्थ्यं तथा न भवितुम् अर्हति। यतो हि अत्र सामर्थ्यं तत्र महान्तम् इत्यस्य कुम्भम् इत्यत्र न तु करोति इत्यादि अन्वयः। अतः अत्र सापेक्षम् असमर्थवत् भवति। एवेतो हि महान्तम् इति शब्दः कुम्भं तत्र अपेक्षते। अनन्तरं तत्र कुम्भ इत्यस्य करोति क्रियायाम् अन्वयः साक्षात् महान्तम् इत्यस्य करोति इत्यनेन अन्यः तथा नास्ति। अतः समुदायस्य तथा सत्त्वात् अत्र तथा भूतस्य तत्र सामर्थ्याभावात् यतो हि सापेक्षम् असमर्थवत् भवति। महान्तम् इत्यस्य तत्र सामर्थ्याभावात् अत्र अण्प्रत्ययः न भवितुम् अर्हति समर्थग्रहणे सामर्थ्यात्। अतएव अत्र कैयटः कथयति महत्वयुक्तस्य कुम्भस्य करोति न सामर्थ्यम् अस्ति। यदि चात्र प्रत्ययः स्यात् तदा कुम्भ शब्दस्य कार्यशब्देन समासे कृते कारार्थम् एकार्थी भावात् महशब्देन समासः न स्यात्। सुबन्त समुदायस्यापि असुबन्तत्वम्। यतो सुबन्त समुदायोऽपि असुबन्तं भवति। उपपद समासतृतीयान्तस्य शुभग्रहणस्य निवृत्तौ अपि प्रथमान्तस्य अनुवर्तनात् समासाभावः अत्र समासः न भवितुम् अर्हति। एवं तत्र उक्तं वर्तते। अर्थात् उत्पन्नति तेन सूत्रेण तत्र समासः न स्यात् असामर्थ्यात्। यत्तावत् उच्यते समर्थग्रहणं कर्तव्यम् इति अत्र पुनः विचारः भवति। समर्थग्रहणं यत् कर्तव्यम् इति भवता यत् उच्यते तत्र वस्तुतः अत्र समर्थग्रहणस्य आवश्यकता नास्ति। यत्तावत् उच्यते समर्थग्रहणं कर्तव्यं न कर्तव्यम् इति। कथं न कर्तव्यं? धातोरिति वर्तते। धातोः कर्मणि अण् भवति। कर्मणि उपपदे धातोः अण् भवति इति एतस्य वाक्यस्य स्वरूपं वर्तते। तत्र संबंधात् एतद् गन्तव्यं यस्य धातोः यत् कर्म। तो संबंधात् यतो हि कर्म इति संबंधवाची शब्दः वर्तते। कथं संबंधवाची शब्दः वर्तते सः? यतो हि अत्र कर्मत्व संबंधेन कुम्भ इत्यस्य क्री धातौ अन्वयः भवति। अतः तादृशः अत्र संबंधः। तो संबंधादेव यन्निरूपित तत्र कर्मत्वं वर्तते तस्मात् धातोः एव अत्र अण् प्रत्ययः भविष्यति इति तस्य आशयः। यतो हि अत्र कुम्भं करोति इत्यत्र क्री धातुम् आदाय एव अत्र कुम्भे कर्मत्वं वर्तते। करोति नाम निर्वर्तयति, सम्पादयति, उत्पादयति। एवं उत्पादनानुकूल व्यापारः अत्र क्री धातोः अर्थः अत्र वर्तते। तस्मिन् समये अत्र उत्पादन रूपं यत् अत्र फलं वर्तते तदाश्रय अत्र कुम्भः अस्माद् फलाश्रयत्वात् कर्मत्वं क्रीधातु रूपित कर्मत्वम् अत्र वर्तते कुम्भे इति कृत्वा तत्र संबन्धात् एतद् गन्तव्यं यस्य धातोः यत् कर्म तस्मिन् कर्मणि उपदे तस्मात् धातोः अत्र अण् प्रत्ययः भवति इति तस्य तात्पर्यमायाति। फलतः अत्र समर्थग्रहणं विनापि कार्यं सिद्ध्यति। फलतः समर्थग्रहणस्य तादृशी आवश्यकता अत्र न प्रतीयते इति भाष्यकारस्य आशयः। यदप्युच्यते क्रियमाणे चापि समर्थग्रहणे महान्तं कुम्भं करोतु इत्यत्राय प्राप्नोतु उपपदमिति महतीयं संज्ञा क्रियते। तत्र कश्चन आक्षिपति, अयि भो
अत्र समर्थग्रहणं क्रियमाणेपि अत्र महान्तं कुंभं करोति इत्यत्र अण्प्रत्ययः स्यात्। कथम् अण्प्रत्ययः स्यात्? यतो हि अत्र उपपदम् उच्यते, इयं महती संज्ञा वर्तते। महती नाम तत्र आकृत्या तस्य स्वरूपं महत् वर्तते, एतस्य संज्ञा अतएव महती संज्ञा वर्तते। तत्र संज्ञा कीदृशी? संज्ञा नाम यतो न लघीयः, यथा टी संज्ञा, भू संज्ञा, घ संज्ञा एवं भूता है, एता संज्ञा लघु तत्र लघवः सन्ति। इयं खलु संज्ञा तत्र उपपदम् इति रूपेण तत्र महती संज्ञा वर्तते। तो या महती संज्ञा भवति सा अन्वार्थिका भवति, अर्थात तस्य संज्ञा वाचक पदस्य यः अर्थः सः अर्थः यत्र वर्तते तस्यैव सा संज्ञा भवति। अत्रापि उपपदम् इति महती संज्ञा वर्तते। महतीयं संज्ञा क्रियते। संज्ञा च नाम यतो न लघीयः, कुत एतत् लघ्वर्थं हि संज्ञाकरणं। तत्र महत्या संज्ञाकरणे एतत् प्रयोजनम् अन्वर्थ संज्ञा यथा विज्ञायते। अन्वर्थ संज्ञा अर्थम अनु इति अन्वर्थ, अर्थात तस्य पदस्य यः अर्थः सः अर्थः तत्र संज्ञावाचक शब्दे विज्ञायेत, तत्र संज्ञिनि सः अर्थः स्यात्। अत्र उपपद इत्यस्य अर्थः का भवति? उपोच्चरितं पदम् उपपदम्। उपनाम समीपोच्चरितं पदम्। यथा कुंभं करोति इत्यत्र क्रीधातोः समीपवर्ती पदं भवति कुंभम् इति, तस्य अत्र उपपद संज्ञा भवति। महान्तं कुंभम् इत्यत्र उत्थान भवति। यच्च अत्र उपोच्चरितं न तत्पदम्। अतः उपोच्चरितं किमस्ति? उपोच्चरितं वर्तते अत्र महान्तं कुंभम् इति समुदायः। तो यह समुदायः अत्र उपोच्चरितं वर्तते, न तत्पदं वर्तते। यदो हि पद समुदाय पदत्वं न भवति। अत्र पदत्वं महान्तं इत्यत्र वर्तते, कुंभम् इत्यत्र वर्तते, किन्तु महान्तं कुंभम् इति समुदाय पदत्वं नास्ति। फलतः अत्र समुदायस्य तत्र पदत्वाभावात् अत्र न तत्पदम् इत्युक्तिः वर्तते भाष्यकारस्य। अथ च यच्च पदं न तदुपोच्चरितं, केवलं महान्तम् इति पदं यदा उच्यते, यत् पूर्वं पठितं वर्तते तत्पदं पृथक्तया भवितुमर्हति, किन्तु तत्पदम् उपोच्चरितं नास्ति। अतः अत्र महान्तं कुंभं करोति इति विषये महान्तं कुंभम् इति समुदायस्य उपपदत्वाभावात्, अथ च केवलं महान्तम् इति गृह्यते चेत् तस्यापि तत्र उपोच्चरितत्वाभावात् अत्र उपपद संज्ञैव न स्यात्। यदा उपपद संज्ञैव न स्यात् तर्हि अत्र उपपदवति नारायण तत्र उपपदवतिं इति सूत्रेण, तत्र उपपदमति इति सूत्रेण अत्र कर्मण्यण् इति सूत्रेण अत्र अण्प्रत्ययः न स्यात्, उपपदवति सूत्रेण समासः न स्यात् इति अत्र विषयः समागतः। यत्र अतएव भाष्यकारः कथयति यत्र यच्चात्रोपोच्चारितम् एवं तत्र यच्चात्रोपोच्चारितं न तत्पदं यच्च पदं न तत् उपोच्चारितम् इति भाष्यपङ्क्तिः। एतस्याः तात्पर्यं वर्तते यच्च अत्र उपोच्चारितं, किन् अत्र उपोच्चारितं वर्तते महान्तं कुंभ इति, न तत्पदं समुदायत्वात् पदत्वाभावः। यच्च पदं वर्तते केवलं महान्तम् इति, न तत् उपोच्चारितं मध्ये कुंभम् इत्यस्य व्यवधानस्य सत्त्वात्। एवं एतस्य तात्पर्यं कैयटेनापि व्याख्यातम्। अग्रे भाष्यकारः कथयति यावता च इदानीं पदगन्धोऽस्ति पदविधिरयं भवति। यावता चेदानीं पदगन्धः, अत्र गन्ध शब्दः संबंधवाची वर्तते। पदगन्धानां पदसंबन्धः यस्मिन् यस्मिन् विधौ, पदगन्धानाम
पद संबंधो भवति सह विधि सर्वोपि सह विधि पद विधि भवति इति कथनस्य आशयः। अतः भाष्यकारः कथयति यावता चेदानीं पदगन्धोऽस्ति पद विधिनयं भवति। पदगन्धः नाम पदसम्बन्धः। तथा अत्र नागेशभट्टः प्रतिभाष्ये पदगन्धशब्दः सम्बन्धवाची इति तत्र नागेशभट्टः गन्धशब्दस्य सम्बन्धार्थं प्रतिपादयति। स च महासंज्ञाबलात् प्रत्यय विधौ पदत्वेन निमित्तत्वात् स्पष्ट एव इति कथयति। असामर्थ्यात् प्रत्याभावे च उपपदसंज्ञापि फलाभावात् न इति उपपदसंज्ञायां समर्थवचनम् अनर्थकम् इति नागेशभट्टेन अत्र प्रतिपादितम्। अत्र पदविधिश्च समर्थानां भवति। पदविधि कुत्र भवति? समर्थानां। यत्र समर्थः भवति तत्रैव पदविधिः भवति। समर्थानाम् एकार्थी भावरूपः समर्थः अत्र स्वीक्रियते वैयाकरणैः। तत्र असामर्थ्यात् यतोहि अत्र महान्तं घटं कुंभं करोति इत्यत्र महान्तम् इत्यस्य सम्बन्धः वर्तते कुंभपदे। कुंभम् इत्यत्र तस्य करोतिना सम्बन्धः नास्ति। तो सापेक्षत्वात् फलतः अत्र सापेक्षम् असमर्थपद भवति। महान्तम् इति कुंभं सापेक्षते यतोहि यत् किमपि विशेषणं तद् विशेषम् अपेक्षते। महान्तम् इति विशेषणपदं तस्य विशेषं वर्तते कुंभम् इति पदं तत्र अपेक्षते इति कृत्वा सापेक्षम् अत्र कुंभपदं भवति। महान्तम् इति पदं भवति। फलतः तस्य सापेक्षत्वात् अत्र सामर्थ्याभावः सापेक्षम् असमर्थवत् भवति इति भाष्यवचनः। अतः समर्थाभावात् अत्र विधिरेव न स्यात् इति अत्र समाधानं सम्यक्तया भगवता भाष्यकारेण अत्र प्रतिपादितम्। अग्रे तावत् विचारः भवति भवतु नाम एतस्य विषय समाधानं जातम्। किन्तु कुत्रापि एवं भूतः विषयः यत्र च्वर्थः गम्यते तत्र किम् अणप्रत्ययः भवति न वा भवति, तस्य उपपदसंज्ञा भवति वा न वा भवति। यतोहि पूर्वोपपदसंज्ञा सा तदैव अणप्रत्ययः। अत्र प्रसंगः उपपदसंज्ञाविषयकः वर्तते। यतोहि तत्रोपदं सप्तमीस्थम् इति सूत्रं तत्र उपपदसंज्ञा विधायकं वर्तते इति कृत्वा तद्विषयकः एव सर्वोऽपि विचारः अत्र वर्तते। अथ च्यन्ते उपपदे किम् अडा भवितव्यम् अकुंभं कुंभं करोति इति कुंभी करोति मृदम् इति। अत्र एतद्विषये तत्र प्रश्नः। यतोहि अकुंभं कुंभं करोति अत्रापि उपपदत्वं स्यात्। कुंभम् इति वर्तते कर्म, तस्य कर्मणः अत्र उपपदत्वात् उपपदसंज्ञा स्यात्। उपसंज्ञायां जातायाम् अत्र कर्मण्यणि सूत्रेण अणप्रत्ययः स्यात्। तर्हि अणप्रत्ययः भवति वा न वा भवति इति प्रश्नः। एतस्मिन् विषये अत्र कैयटः तत्र सम्यक्तया एतस्य भाष्यग्रन्थस्य प्रश्नग्रन्थस्य व्याख्यानं विदधाति। इह क्वचित् सापेक्षत्वे प्रत्ययः न भवति महान्तं पुत्रम् इच्छति। क्वचित् सापेक्षत्वे प्रत्ययः न भवति यथा पूर्वोक्तं महान्तं कुंभं करोति एवं महान्तं पुत्रम् इच्छति। क्वचित् तु भवति माणवकं मुण्डयति। अतः कुत्र प्रत्ययः भवतु कुत्र न भवतु अत्र संदेहः भवति। च्यन्त्यस्य अव्ययत्वेपि कर्मत्वं मन्यते। यद्यपि यच्यन्तं वर्तते तत्र अव्ययं भवति तर्हि अव्ययत्वेपि तत्र कर्मत्वं मन्यते। कथं? सत्त्वभूतस्य अनिवर्तनात्। यतोहि तत्र यद् द्रव्यं वर्तते तदेव कर्म भवितुम् अर्हति। यद् द्रव्यं नास्ति तद् न भवितुम् अर्हति। द्रव्यं यद् भवति तत् सत्त्वभूतं भवति। सत्त्वभूतस्य तत्र च्यन्ते अव्ययस्यापि सत्त्वात् अत्र सत्त्वभूतत्वं तस्य बाधितं न भवति इति कृत्वा तस्य कर्म संज्ञा भवति। अतः एवं भूतः प्रश्नः भवति यत् अत्र एवं न स्यात्। अर्थात् अत्र कथं न भवति? अणप्रत्ययः। भाष्यकारः अत्र समाददाति न भवितव्यम्
अत्र न भवितुमर्हति। किं कारणं? प्रकृतिविवक्षितत्वात्। प्रकृतिविवक्षायां चिः विधीयते। यदा प्रकृतिः विवक्षिता भवति तदा चिः भवति। फलतः अत्र चि प्रत्ययः प्रकृतिं सापेक्षते। तो प्रकृतेः अत्र अपेक्षितत्व, प्रकृतेः अत्र अपेक्षितत्वात् अत्र सापेक्षं भवति। सापेक्षत्वात् अत्र किं भवति? तो सापेक्षं च असमर्थं भवति। अत्र अतएव अत्र असमर्थः। असमर्थस्य सत्वात् अत्र उपपदसंज्ञानस्य प्रत्ययः न स्यात्। एवम् अत्र विचारः उच्यते। अतएव भाष्यकारः कथयति तत्र न भवितव्यं। किं कारणं? प्रकृतिविवक्षितत्वात् प्रकृतिविवक्षायां चिर विधीयते तत्सापेक्षं सापेक्षं च असमर्थं भवति। अत्र भाष्यकारः एतत् समाधानं तत्र विचार्य अग्रे किञ्चित् कथयति। न तर्हि इदानीम् इदं भवति इच्छाम्यहं काशकटीकारम्। इच्छाम्यहं काशकटीकारम्। अत्रापि न तर्हि इदानीम् इदं सिद्ध्यति। इच्छाम्यहं काशकटीकारम्। अत्र काशकटीकारम् इति कथं सिद्ध्यति? यतोहि काशकटं करोति न तत्र एवं अकाशकटं काशकटं करोति इति काशकटीकारः। तं काशकटीकारं। तो इच्छाम्यहं काशकटीकारम् इति। तो अत्र कथं स्यात्? काशकटीकारम् इति रूपं कथं स्यात्? यदि भवान् कथयति अत्र प्रकृतिम् अपेक्षते चि प्रत्ययः। यदा प्रकृतिम् अपेक्षते तदा सापेक्षं भवति। सापेक्षम् असमर्थवत् भवति। तर्हि इच्छाम्यहं काशकटीकारम् इत्यत्र काशकटीकारम् इति रूपं कथं स्यात्? आकाशकटं काशकटं करोति इति काशकटीकारम् इति रूपं कथं स्यात्? तदा उच्यते अत्र इष्टमेव एतत् गोनर्दीयस्य। गोनर्दीयस्य एतत् इष्टमेव अर्थात् गोनर्दीयः ततः तत्र अत्र स्वकीयम् इष्टं मन्यते। कथं भवति इति विषये कैयटः अत्र समादधाति। काशान् कटीकरोति। काशान् कटीकरोति इत्यत्र तु इष्ट्या अण प्रत्ययः भवति। यतोहि अत्र एवं स्वरूपं वर्तते। अत्र अकटं कटं करोति इति कटी करोति इति एवं रूपम्। अनन्तरं काशान् कटी करोति इति काशान् कटी करोति इति काशकटीकारः। तं काशकटीकारम् एवं रूपेण यदा विचारः क्रियते तदा तत्र दोषः नास्ति। अतएव प्रदीपकारः तथा अत्र समादधाति। काशान् कटीकरोति इत्यत्र तु इष्ट्या अण् प्रत्ययः भवति। अर्थात यदा एवं क्रियते काशान् तत्र अकाशकाट तत्र एवं यथा अत्र यतोहि अत्र विचारः एवं भवति। यदा काशान् कटान् अकाशान् कटान् काटान् करोति अकाशान् कटान् तत्र आकाशान् कटान् तत्र करोति एवं रूपेण यदा विचारः भवति तदा अत्र तु न भवितुमर्हति। किन्तु अकटं कटं करोति इति कटी करोति काशान् कटी करोति इति रीत्यात्र भवितुमर्हति। तद् न कश्चन दोषः। समासः समासरूपस्यैव चेष्टत्वात् चेष्टत्वेन उपात्तत्वात् काशानां कटीकारः इति वाक्यं न भवति इति प्रदीपकारः तत्र सम्यक् व्याख्यातवान्।
अग्रे तत्र पुनः विचारः भवति निमित्तोपादानं च कर्तव्यं निमित्तम् उपपदं प्रत्ययस्य इति वक्तव्यम्। निमित्तोपादानं च निमित्तम् उपपदं प्रत्ययस्य निमित्तम् उपपदं भवति इति वक्तव्यम्। अत्र विचारणीयमस्ति अनुपादाने ह्यनुपपदे प्रत्यय प्रसंगः चेत् अत्र निमित्तपदस्य उपादानं न स्यात् तर्हि दोषः कः उच्यते। अक्रियमाणे हि निमित्तोपादाने अनुपदे प्रत्ययः प्रसज्यते। यदा निमित्तोपादाने निमित्तोपादानं चेत् न क्रियते तर्हि अनुपपदेऽपि प्रत्ययः प्रसक्तः स्यात् प्राप्तः स्यात्। कथं प्राप्तः स्यात्? तदा उच्यते निर्देशः इदानीं किमर्थः स्यात्? तर्हि यः निर्देशः अत्र कर्मणि यन्निर्देशः वर्तते भवान् कथयति यत्र निमित्तोपादानं करणीयं निमित्तोपादानं चेत् न क्रियते तर्हि यत् अनुपदे प्रत्ययः प्रसज्येत। किन्तु अत्र प्रश्नः भवति निर्देशः यः कर्मणि इति निर्देशः वर्तते कर्मणि उपपदे एवं भूतः यः निर्देशः तस्य निर्देशस्य किं प्रयोजनं स्यात्? कर्मणि इति सप्तमी विज्ञानात् सत्येव कर्मणि प्रत्ययः भविष्यति इति तत्र यत् स्वरूपं वर्तते तस्य किं स्यात्? तदा उच्यते निर्देशात् संज्ञाकरणात्। यः अत्र कर्मणि इत्यादि यः निर्देशः वर्तते सः संज्ञाकरणार्थः वर्तते। प्रत्यय संयोगेन संज्ञा यथा क्रियेत अर्थात तत्र अण प्रत्यय संयोग तत्र अण प्रत्यय विषये यदा कर्मणि इति कर्म संज्ञकं यत् पदम् अत्र निर्दिष्टं वर्तते तस्य उपपद संज्ञा भवति। यदा उपपदे प्रत्ययः तदा उपपद संज्ञां वक्ष्यामि। यदा उपपदे प्रत्यय अर्थात उपपदे परे यदा प्रत्ययः तदा उपपद संज्ञां वक्ष्यामि इति अयं संज्ञाकरणार्थः अत्र निर्देशः करणीयः। तर्हि भवता अत्र निर्देशस्य विषयेऽपि प्रयोजनं भवता दत्तं वर्तते अथ च निमित्तोपादानस्यापि तत्र व्याख्या स्वीकारः भवता कृतः वर्तते। तर्हि किं निमित्तोपादानं करणीयं वा? तर्हि निमित्तोपादानं कर्तव्यम् इति प्रश्नः। भाष्यकारः कथयति न कर्तव्यम्। तत्र वचनम् उपपद संनियोगार्थं तत्र वचनं क्रियते तद उपपद संज्ञा संनियोगार्थं भविष्यति। तत्र वचनं क्रियते यत् उपपद संज्ञा संनियोगार्थम अर्थात उपपद संज्ञा संनियोगार्थम तद् भविष्यति। कर्मणि अण विधीयते तत्र च प्रत्ययः। कर्मणि उपपदे अत्र अण विधीयते तच्च प्रत्ययः भवति। तस्य प्रत्यय की संज्ञा भवति। ननु च अन्यत्र तत्र ग्रहणस्य प्रयोजनम् उक्तम्। किं तत्र ग्रहणं विषयार्थम् इति? किन्तु अग्रे तत्र ग्रहणस्य यत् प्रयोजनं तत्र दत्तं पुनः तत् स्मारयति। ननु च अन्यत्र तत्र ग्रहणं प्रयोजनम् उक्तम् तत्र ग्रहणं विषयार्थम् इति। तर्हि तस्य का कथा स्यात्? यतोहि पूर्वं तु विषयार्थम् इति तत्र समाधानं दत्तम् आसीत्। उच्यते अधिकाराद् अप् एतत् सिद्धं भवति। अर्थात अधिकारादपि तत्सिद्धं स्यात्। तात्पर्यम् इदमेव अत्र आगतम्। तत्र ग्रहणेनैव तत्र विषयत्वमपि सिद्धेत् निर्देशः अपि सिद्धेत् तत्रोपदं सप्तमी स्थम् इत्येव सूत्रस्य स्वरूपं। तेन ये केचन अन्ये विचाराः याश्च जिज्ञासाः समागताः तासां जिज्ञासानां प्रश्नानां वा समाधानं स्वयमेव केवलम् अनयैव रीत्या सिद्ध्यति। पृथक्तया किमपि तत्र योजनस्य आवश्यकता नास्ति। सम्यक्तया भगवता भाष्यकारेण एतत् सूत्रस्य व्याख्यानं विहितम्। अग्रे तत्र सूत्रं वर्तते कृदतिङ् इति। कृदतिङ् इति सूत्रं यद्वर्तते भवन्तः जानन्त्येव। एतत् सूत्रं कृतसंज्ञा विधायकम् इति सूत्रं वर्तते। कृदतिङ् अस्मिन् धात्वाधिकारे तिङ् वर्जितः प्रत्ययः कृतसंज्ञा भवति इति काशिकाकारः एतस्य अर्थं व्याख्याति। अतिङ्ग्रहणम् अत्र वर्तते चीयात् स्तूयात्। अत्र
एतेषां तत्र धातु कृत्संज्ञानसात् इति कृत्वा अत्र अतिग्रहणं कृतं वर्तते। भाष्यकारोऽपि यत्र अतिग्रहण विषये एव पूर्वं शङ्कते। अतिङ् इति किमर्थम्? तस्य उत्तरमपि आयाति। अतिङ् चेन्न भवेत् तर्हि धातु इत्यादिकार्ये विहितः यः प्रत्ययः तस्य कृत्संज्ञा भवति। फलतः अत्र तिप्तझि इत्येतेषामपि तत्र कृतसंज्ञा स्यात्। तेन पचति पठति एतत् कृदन्तं स्यात्। अतः अत्र अतिग्रहणं कृतं वर्तते। भाष्यकारः कथयति अतिङ् इति शक्यम् अकर्तुम्। अतिङ् इति ग्रहणस्य आवश्यकता एव नास्ति। प्रश्नः भवति तर्हि पचति पठति एतेषां तत्र कथं तत्र कृत्संज्ञा न भवेत्? उच्यते धातोः परस्य कृत्संज्ञा भवति। प्राक्चलादेशात् धात्वधिकारः। धातोः परस्य धातोः परं यद् भवति तस्य कृत्संज्ञा भवति। धातोः अधिकारस्तु लस्य इत्यधिकारात् प्राग् वर्तते। तर्हि अत्र दोषः एव नास्ति। प्राक्चलादेशात् धात्वधिकारः इति समाधानमत्र दत्तं। यतोहि अत्र एतस्मिन् विषये धातुः इत्यधिकार विषयेपि अयं विषयः समागतः। यत्र धातुः इत्याधिकारः लस्य इत्यस्मात् प्राग् भवतु अथवा तृतीयाध्याय परिसमाप्तिर्वा भवतु, अग्रे तत्र समाधानं संजातं यत्र धातुः इत्यस्य अधिकारः अध्याय परिसमाप्तं यावद् वर्तते इति समाधानं तत्र जातम् आसीत्। किन्तु अयमपि विचारः तत्र समागतः लादेशात् प्राग् धातोः इति सूत्रस्य अधिकारः तं विषयम् उपादाय अत्र विचारः भगवता भाष्यकारेण क्रियते। एवमपि स्थानिवद्भावात् प्राप्नोति। यतोहि अत्र स्थानिवद्भावः तत्र स्यात्। अथ अतिङ् इत्युच्यमाने यावता स्थानिभावः कथम् इव एतत् सिद्ध्यति। अत्र प्रतिपक्षी अत्र कथयति। यतोहि भवान् कथयति अत्र स्थानिभावात् प्राप्नोति, स्थानिभावः तत्र स्यात्। तदा उच्यते अथ अतिङ् इति उच्यमाने यावता स्थानिभावः कथम् इव एतत् सिद्ध्यति। अर्थात अतिङ् इति प्रतिषेधः स्वाश्रयमेव तिङः कृत्संज्ञां बाधितुम् उत्सहते, न तु अतिदेशशास्त्रेण प्रसक्ताम्। अर्थात कृतसंज्ञां तत्र बाधितुम् उच्यते अतिग्रहणं यत्र तत्र साक्षात् यत्र स्वाश्रयमेव तिङः कृतसंज्ञां बाधितुम् इच्छति। अतिदेशशास्त्रेण प्रसक्तां तु न बाधितुम् अच्छेत्। यतोहि अनन्तरस्य विधिर्भावति प्रतिषेधो वा इति वचनं वर्तते। तदा उच्यते तस्यापि निषेधः भवति। कथं? प्रतिषेध वचन सामर्थ्यात्। यतोहि अत्र चेत् प्रतिषेधः न स्यात् अत्र तर्हि प्रतिषेधः एव अनर्थकः स्यात्। अतः सर्वस्य भवति इति एकं समाधानम्। अपरं समाधानम् उच्यते अथवा तिङ् भाविनः लकारस्य कृतसंज्ञा प्रतिषेधः। अत्र अतिग्रहणम् एतदेव वर्तते। यतोहि धातोः इति सूत्रस्य अध्याय परिसमाप्तेरधिकारस्य सत्त्वात् ये लकाराः भवन्ति लट् लिट् इत्यादि तत्र ये वर्तन्ते तेषां समेषां तत्र कृतसंज्ञा भवति। कथं कृतसंज्ञा भवति? तस्य कार्यम् एवं वर्तते यत् लसि इति सूत्रं यद् वर्तते तस्य अनन्तरमेव एते तत्र यानि अत्र लकार विधायकानि सूत्राणि सन्ति तानि धातो इत्यधिकारे एव वर्तन्ते सर्वाणि सूत्राणि। तो धातो इत्यधिकारस्य अधिकारे तेषां सत्त्वात् तत्र यत् कथनं वर्तते यत् धातो इत्यधिकारे विहितः तिङ् भिन्नः प्रत्ययः कृतसंज्ञकः भवति। फलतः एते समेऽपि तत्र ये लकाराः लट् प्रभृतयः सन्ति तेषामपि तथैव अत्र तत्र संज्ञा भवति, अत्र कृतसंज्ञा भवति एतेषाम्। अतः अत्र सा कृतसंज्ञा एतेषां न स्यात्।
तस्य अत्र वारणार्थम अत्र अयं प्रयासः वर्तते। यतोहि एते लकारादयः ये प्रत्ययाः सन्ति ते सर्वेपि एतस्यैव अधिकारे वर्तन्ते। यथा क्षिप्रवचने लिट्, आशांसावचने लिङ्, नानद्यतन वद क्रियाप्रबन्धो सामीप्यो भविष्यति मर्यादा वचने काल विभागे चार होरात्राणाम् एतानि सूत्राणि एवं भूतानि सन्ति अत्र। अतएव अत्र भाष्यकारः कथयति तिङ्भाविनः लकारस्य कृतसंज्ञा प्रतिषेधः। यतो येषां लकाराणां स्थाने तत्र तिङ् प्रत्ययः भविष्यन्ति, तो तिङ्भाविनः लकारस्य कृतसंज्ञा प्रतिषेधः भवति। अनेन किम् आयातम्? तिङ्भाविनः लकारस्य कृतसंज्ञा प्रतिषेधः इति कथनेन अत्र लटः क्षत्रिसानः प्रथमा समानाधिकरणे इति सूत्रेण लटः स्थाने यत् क्षत्रि इति प्रत्ययः शानिच् इति प्रत्ययः भवति तत्र तेषां कृतसंज्ञायाः प्रतिषेधः न भवति। तत्र कृतसंज्ञा तेषां भवति। किञ्च स्यात् यद्यत्र कृतसंज्ञा स्यात्, अत्र कृतसंज्ञा चेत् स्यात् तर्हि का हानिः? उच्यते अत्र कृत प्रातिपदिकम् इति प्रातिपदिक संज्ञा स्यात् प्रातिपदिका स्वाद्युत्पत्तिः प्रसज्यते। अर्थात कृत तथ्य समासात् सूत्रेण प्रातिपदिक संज्ञा भविष्यति। अत्र पचति इत्यादीनां प्रातिपदिका स्वाद्युत्पत्तिः स्यात्। तदा उच्यते नैष दोषः। एकत्वादिषु अर्थेषु स्वादयः विधीयन्ते। अत्र स्वादि प्रतिपाद्यं किं वर्तते? संख्या। कथं? तत्र द्वैकोर्द्विवचनैकवचने बहुषु बहुवचनम्। अत्र एकत्वविवक्षायां सु इति भवति, द्वित्वविवक्षायाम् औ इति भवति, बहुत्वविवक्षायां जस् इति भवति। एकत्वादिषु अर्थेषु स्वादयो विधीयन्ते। ते अर्थाः संख्यारूपार्थात्र तिङोक्ताः अर्थात् तिङा कथिताः वर्तन्ते। यतोहि अत्र तिप्तझिति सूत्रेण यदा द्वैकोर्द्विवचनैकवचने बहुवचने इत्यनयोः अत्र एकवाक्यता भवति, तर्हि अत्र तिप्तझिति एकवचने तस् इति द्विवचने झि इति बहुवचने एतेषां प्रयोगः भवति। इति कृत्वा अत्र ताः संख्या एकत्वादयः उक्ताः भवन्ति तिङा। फलतः अत्र उक्तार्थत्वात् स्वादीनां प्रवृत्तिरेव न स्यात्। भवतु नाम टाबादयस्तर्हि तिङन्तात् मा भुवन्। अर्थात् तत्र यतोहि प्रातिपदिकत्वात् अत्र अजाद्यतष्टाप् इत्यादि सूत्रैः अत्र टाप् ङीप् इत्यादीनां प्रवृत्तिः स्यात्, सा न भवेति कृत्वा तथा क्रियते। उच्यते अत्र तथापि न भवितुमर्हति। स्त्रियां टाबादयो विधीयन्ते अर्थात् स्त्रीत्वे द्योत्ये इति लिखितं वर्तते। स्त्रीत्वे द्योत्ये तत्र टाप् प्रत्ययः ङीप् प्रत्ययः एते प्रत्ययाः सर्वे भवन्ति। न च तिङन्तस्य स्त्रीत्वेन योगः अस्ति। तदा उच्यते अणादयस्तर्हि तिङन्तान् मा भुवन् इति। अणादि प्रत्ययस्य तदा उच्यते अपत्यादिषु अणादयः विधीयन्ते। अपत्यादिषु अर्थेषु न च तिङन्तस्य अपत्यादिभिः सम्बन्धः अस्ति। अतः तत्रापि अयमपि दोषः नास्ति। अर्थात् तद्धिः प्रत्ययानामपि प्रसक्तिर्न भवितुमर्हति। अथापि कथञ्चित् योगः स्यात्। अथापि कथञ्चित् योगः स्यात् अर्थात् कथञ्चित् यदा योगोऽपि भवति एवमपि न दोषः। कथम्? आचार प्रवृत्तिर्ज्ञाप्यते न तिङन्तात् अणादयः भवन्ति यदयं क्वचित् तद्वितौ तिङ्ग्रहणं करोति। कुत्र? अतिशायरे तविष्ठिनौ तिङश्च तिङन्तादपि तत्र तम प्रत्ययः भवति। पचति तमाः पचति तरः इति भवति चेत् प्रातिपदिके तत्र तिङन्तेभ्यः एते अणादयः स्युः तर्हि स्वयमेव तत्र तम प्रत्ययः तर प्रत्ययः स्यात्। पृथक्तया तिङस्य सूत्रस्य करणस्य किं प्रयोजनं? तो तिङस्य इति सूत्रं यत् क्रियते अनेन ज्ञायते यत् तिङन्तात् तद्धितोत्पत्तिर्न भवति। अतः अणादयः प्रत्ययः न स्यात्। यदि तर्हि पचति पठति ह्रस्वस्य पितृकृत तुक् इति तुक् प्राप्नोति तर्हि तत्प्रयोजनं वर्तते तन्न भवेत् इति कृत्वा तथा ज्ञाप्यते। उच्यते धातु इति वर्तते। धातोः विहितः यः पित् तत्र ह्रस्वस्य धातोः अत्र
तुक् प्रत्ययः भवति, अन्यस्य न भवति पिति परे। अत्र धातुत्वं नास्ति पचति इत्यत्र, अतः पचति इत्यत्र न भवितुमर्हति। एवमपि चिकीर्षति इत्यत्रापि प्राप्नोति, चिकीर्षति इत्यत्र प्राप्नोति, उच्यते अत्रापि न प्राप्नोति। कथम्? अत्रापि शपाभ्योधः, अत्र चिकीर्षति इति कथं किमर्थं वर्तते? यतोहि यदा चिकीर्ष इति अकारान्तः धातुसंज्ञापि तस्य वर्तते, तिप् इति प्रत्ययः वर्तते, ह्रस्वस्य पिति कृत्तुक् इत्यनेन चिकीर्षेत्यर्थ तुगागमः स्यात् इति मत्वा अत्र प्रश्नः। उच्यते अत्रापि तथा न शपाभ्यवधानात् अशपः व्यवधानं वर्तते, एकादेशे कृते नास्ति व्यवधानं, यतोहि अत्र शप प्रत्ययः वर्तते किन्तु अतो गुणे इति पररूपे सति अत्र तु व्यवधानं नास्ति, तर्हि कथम् अत्र न भवति तुक् प्रत्ययः इति प्रश्नः। उच्यते एकादेशः पूर्वविधौ स्थानिवत् भवति, अत्र एकादेशः पूर्वविधौ स्थानिवत् भवति, यदा स्थानिवत् भवति अस्थानिवद्भावात् व्यवधानम् अत्र भवति, व्यवधानसत्त्वात् अत्र तुक् न विधीयते, अतः अत्र अतिग्रहणं प्रत्याख्यातं भवति अनया रीत्या। किन्तु अत्र एवं भूतः यः विचारः दृढ़तरः संजातः तदपेक्षया अतिग्रहणमेव वरम् इति कृत्वा अतिग्रहणं तद्रीत्या प्रत्याख्यातुं न भवति। अतः भाष्यकारः तत्र बहुत्र समाहितवान् यत् तत्र उच्चारणकृतं गौरवम् एव गौरवं न भवति, अपितु विचार तत्र विचाररूपमपि गौरवं भवति। अतः अत्र अतिग्रहण अपेक्षया यः एवं भूतः भूयान् विचारः वर्तते तदपेक्षया अतिग्रहणमेव शोभनम् इत्येवम् एवं भूतः अत्र विचारः भगवता भाष्यकारेण विहितः वर्तते। अतएव अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।